त्वैरसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिकाकमितुरम्बिकाकानने समेत्य भवता समं निशिनिषेव्य दिव्योत्सवं सुखं सुषुपुरग्रसीत् व्रजपमुग्रनागस्तदा समुन्मुखमथोल्मुखैः अभिहतेऽपि तस्मिन् बलातमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतम् बभौ स च निजां तनुं समुपसाद्य वैद्याधरीम् सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहम् मुनीन् क्वचिदपाहसं तैह मां व्यधुर्वाहसं भवत्पदसमर्पणातमलतां गतोऽस्मीत्यसौ स्तुवन् निजपदं ययौ व्रजपदं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारधनदानुगः सकिल शङ्खचूडो बलाः अतिद्रुतमनुद्रुतत्तमथमुक्तनारीजनं रुरोजिथ शिरोमणिं हलभृते च तस्या ददाः दिनेषु च सुहृज्जनैः सहवनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतम् भवन्तममरीदृशाममृतपारणादायिनं विचिन्त्य किमुनालपन् विरहता पिता गोपिकाः भोजराजभृतकस्त्वथ कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्टुनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोऽथ जगति धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमाशु परिघूर्ण्यपशूनां छन्दसां निधिमवाप भवन्तम् तुङ्गशृङ्गमुखमाश्वभियन्तं सङ्गृहय्य रभसातभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्न मदयः सुरलोकं चित्रमद्य भगवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्यां वर्धते च वृषचेतसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेदि इत्थमात्तहसितैः सह गोपैः गेहगस्त्वमववात पुरेश श्रीकृष्णशरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।